ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमिदं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराणं चतुर्थस्कंध षष्ठ अध्याय। महादेव को प्रसन्न करने निमंते ब्रह्मादि देवगणों कैलास गमन। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। मैत्रेय उवाच अथ देवगणाः सर्वे रुद्राणीकैः पराजिता शूलपट्टिशनिश्चिंस गदापरिघमुद्गरैः संच्छिन्न भिन्न सर्वांगा सर्त्विक सभ्याभयाकुलाः। स्वयंभुवे नमस्कृत्य कार्ष्णिन्यत्यन्यद्वेदयन् उपलभ्य पुरैर्वतत् भगवानब्जसम्भव नारायणश्च विश्वात्मा न कस्याधर्मीयतुः। तदा कर्ण्य विभुः प्राह तेजयसि कृतागसि क्षेमाय तत्र सा भूयान् प्रायेण बुभुषताम्। अथापि जूयं कृतक्लेशभवं जे बर्हिषो भागभाजं परादु प्रसादयध्वं परिशुद्धचेतसा क्षिप्रप्रसादं प्रगृहीताङ्घ्रिपद्मम्। आशासानां जीवितमद्धरस्य लोकः सपाल कुपितेन जस्मिन् तमासुदेवं प्रियया विहीनं क्षमापयध्वं हृदिविद्धं दुरुक्तैः। नाहं न यज्ञो न च जुह्यमन्ये जे देहभाजो मुनयश्च तत्त्वं। विद्रोह प्रमाणं बलवीर्ययोर्वा यस्यात्मतन्त्रस्य कौपायं विधिस्ते। स इत्थमादिश्य सुरानजस्तैः समन्वितः पितृभिः सप्रदेशैः जदोषधिष्णान्निलयं पुरद्विष कैलासवद्यै प्रवरं प्रियं प्रभो। जन्मौषधीतपुमन्त्रयोगसिद्धैर्नरेतरैः दुष्टं किन्नरगन्धर्वैरप्सरोभिर्वृतं सदा नानामणिमयैः शृङ्गैर्नानाधातुविचित्रितैः
नानाद्रुम लतागुल्मैर्नानामृगगणावृतैः नानामलप्रस्रवणर्ण्यन्ना नानाकन्दरसानुभिः रमणं विहरन्ति नाम रमणे सिद्धजोषिताम् मयूरकेकाभिरूतं मदान्धाळी विमूर्छितं प्लावितैर्रक्तकण्ठानां पूजितैश्च पतत्रिणाम् आह्वयन्तं विबुद्धस्तैर्द्विजान् कामदुर्गैर्द्रुमैः व्रजन्तम् इव मातङ्गैर्गृह्णन्तम् इव निर्झरैः मन्दारैः पारिजातैश्च सरलैश्चोपशोभितं तमालैः शालतालैश्च कोविदारासनार्जुनैः च्यूतैः कदम्बनैर्पैश्च नागपुन्नागचम्पकैः पाटलाशोकबकुलैः कुन्दैकूरबकैरपि स्वर्णानशतपत्रैश्च वररेणुकजातिभिः कुब्जकैर्मल्लिकाभिश्च माधभिश्च मण्डितं पनसोदुम्बरास्वत्थं प्लक्षण्यग्रोधहिङ्गुभिः भुजैरोषधिभिः पूगैराजपूगैश्च जम्बुभिः खर्जुराम्रातकाम्रादैः त्र्याळमधुकेङ्गुदैः द्रुमजातभिरणैश्च राजितं वेणुकीचकैः कुमुदोत्पलकल्हार शतपत्रवनर्धिभिः नलिनीषु कलङ्कुज खगवृन्दोपशोभितम् मृगैः शाखामृगैः क्रोडैर्मृगेन्द्रैर्रक्षशल्यकैः गवयैः शरभैर्व्याघ्रैर्रुरुभिर्महिषादिभिः कर्णन्त्रैकपदाश्वासैर्निर्जुष्टं वृकनाभभिः कदलीखण्डसंरुद्ध नलिनीपुलिनश्रियम् पर्यस्तं नन्दया सत्या स्नानपुण्यतरोदया विलोक्य भूतेश गिरिं विबुधा विस्मयं जजुः ददृशु तत्र ते रम्या कळकां नाम वै पुरीं वनं सौगन्धिकं चापि यत्र तन्नाम पङ्कजम् नन्दा च वळकनन्दा च सरितौ बाह्यतः पुरः तीर्थपादपदाम्भोज रजसातिव पावने जयो सुरस्त्रियः क्षत्ररवरुह्य स्वधिष्णुतः क्रीडन्ति पुंससिञ्चन्त्यो विगाहरतिकर्षितः जयोस्तत् स्नानविभ्रष्ट नवकुङ्कुमपिञ्जरं वितृषोऽपि पिबन्त्यम्भ पाययन्तो गजागजिः तारहेम महारत्नविमानशतसङ्कुलां जुष्टां पुण्यजनस्त्रीभिर्यथाखं सदळीद्गणम् हित्वा जक्षेश्वरपुरीं वनं सौगन्धिकं च तत् द्रुमैः कामोदुभैर्हृद्यं चित्रमल्लफलच्छदैः रक्तकण्ठखगानीकस्वरमण्डितषट्पदं कलहंसकुलपृष्ठं खरदण्डजलाशयं वनकुञ्जरसंहृष्ट हरिचन्दनवायुना अधिपुण्यजनस्त्रीणां मुहुर्उन्मत्तन्मनः वैदुर्यकृतसोपानावाप्य उत्पलमालिनी प्राप्तं किं पुरुषैर्दृष्ट्वा आराध्य सयोजन शतोत्सेध पादनो विटपायत पर्यकृत्याचलाच्छायो निर्निढस्तापवर्जितः तस्मिन् महायोगमये मुमुक्षुशरणे सुरा ददृशु शिवमासीनं त्यक्तामर्षं विवान्तकम् सनन्दानद्दैर्महासिद्धैः शान्तैः संसातविग्रहम् उपास्यमानं सखा च भर्त्रा गुह्यकरक्षसाम् विद्यातपोयोगपथम् आस्थितं तमधीश्वरं चरन्तं विश्वसुहृदं
वात्सल्यो लोकमङ्गलम् लिङ्गं च तापसाभीष्टं भस्मदण्डजटाजिनम् अङ्गेन सन्ध्याभ्रूरुचा चन्द्रलेखां च बिभ्रतम् उपविष्टं दर्भमय्यां वृष्यां ब्रह्म सनातनं नारदाय प्रवोचन्तं पृच्छते शृण्वतां सतां उत्तरो दक्षिणे सव्यं पादपद्मं च जानुनि बाहुं प्रकोष्ठ्यमाणाम् आसीनं तर्कमुद्रया तं ब्रह्मनिर्वाणसमाधिमाश्रितं द्वीपाश्रितं गिरिसंयोगकथां सलोकपाला मुनयो मनूनाम् आद्यं मनुं प्राञ्जलः प्रणेमुः तं ब्रह्मनिर्वाणसमाधिमाश्रितं द्वीपाश्रितं गिरिसंयोगकक्षां सलोकपाला मुनयो मनूनाम् आद्यं मनुं प्राञ्जलः प्रणेमुः स तूपलभ्य गतमात्मजोनिं सुरासुरैः उत्थाय चक्रे शिरसाभिवन्दन महत्तमः कस्य जतैव विष्णुः तथा परे सिद्धगणा महर्षिभिः देवैः समन्तादनुनीललोहितं नमस्कृतः प्राह शशाङ्कशेखरं कृतप्रणामं प्रहसन्निवात्मभूः ब्रह्मोवाच जाने त्वामीश्वं विश्वस्य जगतो जनिबीजयो शक्ते शिवस्य च परं यत्तद्ब्रह्म निरन्तरं त्वमेव भगवन् एतत् शिवशक्त्यो स्वरूपयो विश्वं सृजसि पाश्यसि क्रीडन्नुर्नपटो यथा त्वमेव धर्मार्थजुगाभिपत्तये दक्षेण सूत्रेण ससर्जिताध्वरम् त्वयैव लोके अवसिताश्च सेतवो जान्ब्राह्मणाः स्मद्र धतधृतव्रताः त्वं कर्मणां मङ्गलमङ्गलानां कर्तृष्मलोकं तनुषे स्वपरं वा अमङ्गलानां च तमिश्रलूनं विपर्जयः केन तदेव कस्यचित् न वै सतां तच्चरणार्पितात्मनां भूतेषु सर्वेषु विपश्यतां तव भूतानि चात्मन्या पृथग्दृश्य पृथग्दिदृक्ष्यतां प्रायेण रोषभिः अभवेत् यथा पशुं पृथग्धियः कर्मदृशो दुराशया परोदयेनारपित हृदूर्जोनिशं परान् दुरुक्तैर्वितुदन्तरुन्तुदास्तान्मा बधिद्दैर्यवधान् भवद्विध यस्मिन् यदा पुष्करनाभमायया दुरन्तया सृष्ट धियः पृथग्दृशः कुर्वन्ति तत्र ह्यनुकम्पया कृपां न साधवो दैवबलात्कृते क्रमम् भवांस्तु पुंसः परमस्य मायया दुरन्तया सृष्टमतिः समस्तदृक् तया हत्मा सनु कर्मचेतः स्वनुग्रहं कर्तुं ह्यार्हसि प्रभो कुर्वद्धरोश्च धरणं हतस्य भो त्वया समाप्तस्य मनो प्रजापते न यत्र भागं तव भागिनो ददुः कुजोज्विनो येन मखो नियते जीवदात् दजमानोऽयं प्रपद्येताक्षिणी भग भृगो श्मश्रुणि रोहन्तु कृष्णोदन्ताश्च पूर्ववत् देवानां भग्नगात्राणां ऋत्विजां चायुधास्मभिः भवतानुगृहीतानाम् आशु मन्यो स्तनातुरम् एष ते रुद्रभागेस्तु जदुशिष्टो ध्वरस्य वै यज्ञस्ते रुद्रभागेन कल्पतामद्य यज्ञः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रसान्त्वनं नाम षष्ठोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।